श्री गोवर्धन पूजा गौ माता स्तोत्रम। ओम दन्ते सुमरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ओम दन्ते सुमरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ओम दन्ते सुमरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे
जाह्नवी नदी नाना द्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ॐ दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ॐ दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति
तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ॐ दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ॐ दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ॐ दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने
ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ॐ दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ॐ दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम्
धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ॐ दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ॐ दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ॐ दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती
खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ॐ दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। ॐ दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वः खुराग्रे सुचपन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नाना द्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु
गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्ति तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः।